सुगन्धिं पुष्टिवर्धनं पुष्टिवर्धनगो सुगन्धिगो सुगन्धिं पुष्टिवर्धनं सुगन्धिमिति सुगन्धिं पुष्टिवर्धनमिति पुष्टिवर्धनं उर्वारुकमिव बन्धनात् बन्धनात् दुर्वारुकमिवोर्वारुकमिव बन्धनात् उर्वारुकमिवेत्युर्वारुकम् इव बन्धनान् मृत्योर्मृत्योर्बन्धनान् बन्धनान् मृत्योः मृत्योर्मुक्षीय मुक्षीय मृत्योर्मृत्योर्मुक्षीय मुक्षीय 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 मामृतादमृतान् मामृतात् अमृतादित्यमृतात् पतिवेदनमित इतः पतिवेदनमितः पतिवेदनमिति पतिवेदनम् इतो मुक्षीय मुक्षीयेत इतो मुक्षीय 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 मुतो मुतो मुतः अमृत इत्यमुतः ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् हरिः ॐ